चतुर्थोऽध्यायः कैवल्यपादः। जन्मौषधिमन्त्रतपः समादिच्छः सिद्धयः चात्यन्तरपरिणामः प्रकृतया पुरात् निमितं प्रयोजकं प्रकृतीनां वरदभेदस्तु ततः क्षेत्रकवत् निर्माणचितान्यश्मितमात्रात् प्रवृत्तिभेदे प्रयोजकं चितम् एकम् अनेकेषां तत्र ध्यानजम् अनाशयं कर्म अशुक्ल अकृष्णं योगिनस्त्रिविधभितरेषां ततस्तद्विपाकानुगुणानामेव अभिव्यक्तरप्वासनानां जातिदेशकालविवहितानां प्यानन्तर्य स्मृतिसंस्कारयोर एकरूपत्वात् तासामनादित्वं च शिष्यो नित्यत्वात् हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेशामभावेत्तद्भावः अतीत अनागतं स्वरूपतो अस्त्यद्वभेदात्तर्माणां ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वात् वस्तुतत्त्वं वस्तुशाम्येचीतभेदा तयोर्विभक्तः पन्थः न चैक्षिततन्त्रं वस्तु तत्प्रमाणकं तदा किम स्यात् तदुपरागापेक्षितवाचचितस्य वस्तु ज्ञातज्ञातं सदा ज्ञातश्चितवृतयस्तत्प्रभोः पुरुषस्य परिणामित्वात् न ततश्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणं चितान्तरदृश्ये बुद्धिबुद्धेरप्रतिशङ्ग स्मृतिशङ्करश्च चितेरप्रतिसङ्क्रयामायास्तदाकारापतस्वबुद्धिसंवेदनं द्रष्टुदृश्योपरक्तं चितं सर्वार्थं तदसङ्ख्येयवासिना विश्रितमपि परार्थसंहत्यकारित्वात् विशेषदर्शीन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्रागभारं चितं तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः आनमेषां क्लेशवदुक्तं प्रसङ्ख्यान्यप्यकुशितस्य सर्वथा विवेकख्यातिधर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलाप्यतस्य ज्ञानस्यानन्त्याजज्ञेयम् अल्पम् ततः कृतार्थनां परिणामक्रमसमाप्तेर्गुणानां क्षणप्रतियोगिपरिणामपरान्तनिग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठावाचितिशक्तिर् इति पतञ्जलिविरचिते योगसूत्रे चतुर्थः कैवल्यपादः इति श्रीपातञ्जलयोगसूत्राणि।